नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। शक्ति रामकृष्णे स्थिता हि सा सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ह्यस्तने पाठे शक्तिरेव विभक्त्यर्थः इति मतं कौण्डभट्टेन उपपादितं। तत्र तन्मतोपपादनार्थं युक्तयः अपि दर्शिताः। सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थं भाष्यमपि प्रमाणतया उपस्थापितम्। अतः शक्तिः यथायथं विभक्त्यर्थः इति बोधनाय कारिकायां आश्रयोवधिरुद्देश्यं संबंधः शक्तिरेव वा यथायथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः। अस्यां कारिकायां शक्तिरेव वा यथायथं विभक्त्यर्थः इति भट्टोजी दीक्षितेन प्रतिज्ञातं कौण्डभट्टेन वैयाकरण भूषण सारे उपपादितम्। तदनन्तरं नैयायिकाः क्वचित् स्थले द्वितीया विभक्तेः लक्षणां कुर्वन्ति। यथा घटं जानाति इत्यादौ द्वितीया विभक्तेः ज्ञान विषयत्वे लक्षणां कुर्वन्ति। तर्हि कुतः लक्षणां कुर्वन्ति? यतोहि घटं जानाति इत्यस्मात् वाक्यात् घट विषयकं ज्ञानम् इत्याकारकः बोधः लोके जायते। तदनुरोधेन घट शब्दात् समागतायाः द्वितीया विभक्तेः ज्ञान विषयत्वे लक्षणां कुर्वन्ति। द्वितीया विभक्त्यर्थ ज्ञान विषयत्वे द्वितीया प्रकृत्यर्थस्य घटस्य वृत्तित्व संबंधेन अन्वयः। एवञ्च घट वृत्ति या विषयता तादृश विषयता निरूपकं ज्ञानम् इति वाक्यार्थ बोधः तस्य बोधस्य परिष्कारः एवं भवति। तर्हि द्वितीया विभक्तेः ज्ञान विषयत्वम् अर्थः। ज्ञान विषयत्वम् अर्थः द्वितीया विभक्तिः शक्त्या बोधयितुम् असमर्था। यतोहि कर्मणि द्वितीया भवति। कर्मत्वं तु
नैयायिकानां मतेपि ज्ञान विषयत्व रूपम कर्मत्वम न भवति अपितु परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलशालित्व रूपम कर्मत्वम तैरपि इष्टं वर्तते। एतादृश कर्मत्वं तु द्वितीया विभक्त्या घटं जानाति इत्यादि स्थले न बोध्यते। अतः द्वितीया विभक्तेः ज्ञान विषयत्वे तैः लक्षणा क्रियते। एवमेव यत्र आधेयत्वं द्वितीयार्थः तादृश स्थलेपि द्वितीया विभक्तेः आधेयत्व रूपे अर्थे लक्षणा अंगीक्रियते। इत्येवं प्रकारेण विभक्तेः लक्षणां नैयायिकाः बहुत्र बोधानुसारेण स्वीक्रियते। लक्ष विभक्तौ विभक्तेः लक्षणा स्वीकारः वैयाकरणेभ्यः न रोचते। अतः लक्षणावादिनां घटं जानाति इत्यादौ द्वितीया विभक्तेः ज्ञान विषयत्वे लक्षणावादीनां नैयायिकानां मतं खण्डयितुं कौण्डभट्टैः आरभ्यते। घटं जानाति इत्यादौ ज्ञान विषयत्वे लक्षणा इति वदन्तं बह्वाकुलं नैयायिकं प्रत्याह। सुपाम कर्मादयोप्यर्था संख्या चैव तथा तिङां प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा इति। कः अभिप्रायः? अत्र वैयाकरणैः इदं वक्तव्यं वर्तते यत् विभक्तेः लक्षणा स्वीकारः नोचितः इति वैयाकरणैः इष्टं वर्तते। लक्षणा स्वीकारः किमर्थं न उचितः वर्तते? तर्हि उच्यते विभक्तेः यदि लक्षणा स्वीक्रियते तर्हि लाक्षणिक विभक्ति घटित पदस्य असाधुत्वं स्यात्। घटं जानाति इत्यादौ यदि अम् विभक्तेः लक्षणांगी क्रियेत तथा सति लाक्षणिकी विभक्तिः अम् विभक्तिः तद् घटितं रूपं घटमिति तस्य असाधुत्वापत्ति स्यात्। तथा च एतादृश लाक्षणिक विभक्ति घटित शब्दस्य यज्ञे कर्मणि प्रयोगे नान्द्रितं वदेत् इति निषेध विषयतायाः सत्वेन प्रायश्चित्तं स्यात्। तस्य प्रायश्चित्तस्य निवृत्त्यर्थं पुनः प्रायश्चित्तीयेष्टिं नैयायिकः कुर्यात्। तस्मात् द्वितीयान्त प्रयोगानाम् असाधुत्वं यथा न भवेत् तदर्थं विभक्तेः लक्षणा न करणीया इति सारांशः वर्तते। किन्तु इदानीं विभक्तेः लक्षणा यदा क्रियते तदानीं घटं जानाति इत्यादि स्थले घटं, पशुं जानाति इत्यादि स्थले पशुम् इति पदस्य, घटं जानाति इति स्थले घटमिति पदस्य कथम असाधुत्वं स्यात् इति प्रतिपादनीयं खलु। यदा द्वितीया विभक्तेः लक्षणांगी क्रियते, तृतीया विभक्तेः वा लक्षणांगी क्रियते, कस्याश्चित् विभक्तेर्वा लक्षणांगी क्रियते, तदा लाक्षणिक विभक्ति घटक द्वितीयांतस्य असाधुत्वं, तृतीयांतस्य असाधुत्वं अर्थात सुबन्तस्य साधुत्वम् असाधुत्वं स्यात् इति वैयाकरणैः प्रतिपादनीयमस्ति। किन्तु कथम असाधुत्वं भवति? तदर्थम् इयं कारिका आगता। सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङां प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा।
प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा अयं कारिकांश एव लाक्षणिक विभक्त्यंत पदस्य असाधुत्व प्रयोजकः वर्तते। सुपाम कर्मादयोप्यर्था संख्या चैव तथा तिङाम् अनेन कारिकांशेन केवलं सुपाम के अर्थाः तिङाञ्च के अर्थाः इत्येव प्रतिपाद्यते। तेन लाक्षणिक विभक्त्यन्तस्य सुबन्तस्य असाधुत्व प्रतिपादनं न भवति। किंतु प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा अनेन अंशेन तु लाक्षणिक सुबन्तस्य असाधुत्वमपि प्रतिपादितं भवति। कुतः इति चेत् क्रमेण पश्यामः। सुपाम कर्मादयोप्यर्था सुपाम सुप् प्रत्ययस्य सुप् प्रत्ययस्य इत्युक्ते सुप्तोन्नाम सुप्तोन्नाम स्वादिपांत समुदाय घटकत्वम्। सुप्तोन्नाम तर्हि स्वादिपांत समुदाय घटकानां सुवौजस् अम् औष्ठष्टाभ्यां भिस् एते स्वादिपांत समुदाय घटकाः वर्तन्ते। सुपाम इत्युक्ते स्वादिपांत समुदाय घटकानां कर्मादयः अर्थ अपि अर्थाः। तर्हि आदिपदेन अत्र करण संप्रदान अपादान संबंध अधिकरणानां ग्रहणम्। तर्हि स्वादिपांत समुदाय घटकानां प्रत्ययानां कर्म करण संप्रदानापादान संबंधाधिकरणम् एते अर्थाः भवन्ति। अपि शब्देन शक्ति ही कर्मत्वं कारणत्वं कर्तृत्वं संप्रदानत्वं अपादानत्वं अधिकरणत्वं एते अर्थाः भवन्ति। संख्या चैव तथा तिङाम् तिङ् विभक्तेः संख्या अर्थः वर्तते। तिङ् विभक्तेः संख्या अर्थः तिङर्थः संख्या। तर्हि एकवचनातिरिक्त तिङः केचन संख्यार्थकत्वं स्वीकुर्वन्ति। एकवचन संज्ञकस्य तिङः संख्यार्थकत्वं न वर्तते। इदं मतं व्युत्पत्तिवादे निष्कर्षानुसारिणस्तु इति ग्रंथेन प्रतिपादितं वर्तते। निष्कर्षानुसारिणस्तु एकवचन संज्ञक तिङः न एकत्व संख्या रूपार्थ बोधकत्वम्। कुतः इति चेत् इदानीं यत्र संख्या प्रकारक शाब्द बोधः अनुभव सिद्धः तत्र संख्यायाः यत्किंचित् पदनिष्ठ वृत्त्या उपस्थितिः अपेक्षते। तर्हि सुबन्तस्य प्रयोगः वर्तते तिङन्तस्य प्रयोगः वर्तते। यथा सः घटं पश्यति इति प्रयोगः। तर्हि अत्र सुप्रत्ययेनापि एकत्व संख्यायाः बोधः भवितुमर्हति। तिङ् प्रत्ययेनापि एकत्व संख्यायाः बोधः भवितुमर्हति। तर्हि घटः सः घटं पश्यति इत्यस्मात् वाक्यात् जायमाने शाब्दबोधे घटत्वे प्रकारतया भासमाना या संख्या सा संख्या किं पदनिष्ठ वृत्त्या उपस्थापिता वर्तते
तर्हि अत्र सुपदनिष्ठ वृत्त्यापि उपस्थापिता सा संख्या अस्ति इति वक्तुं शक्यते। यतो हि संख्यावादीनां प्रथमार्थ संख्यावादीनां नये प्रथमा विभक्तेः संख्यार्थः अस्ति खलु। तर्हि अत्र संख्या अर्थः सुप्रत्ययस्य इति वक्तुं शक्यते। एवञ्च तिङ् प्रत्ययेनापि संख्या उपस्थापयितुं शक्यते। अतः अस्मिन् स्थले तु निर्णेतुं न शक्यते यत् एकवचन संज्ञक सुप्रत्ययस्य अर्थः संख्या वर्तते अथवा एकवचन संज्ञक तिङ् ति इत्यस्य अर्थः संख्या वर्तते इति निर्णेतुं न शक्यते। यदि प्रमाणान्तरेण एकवचन संज्ञक सुप्रत्ययस्य अर्थः एव एकत्व संख्या इति निर्णयः स्यात् तदा सः घटः घटं पश्यति, देवदत्तः घटं पश्यति इत्यत्र स्वर्थ एकत्व संख्या वर्तते अथवा तिङर्थ एकत्व संख्या अस्ति इति निर्णेतुं शक्यते न वा? शक्यते। तर्हि प्रमाणान्तरेण स्वर्थ एकत्व संख्यायाः एव एकवचन संज्ञक तिङन्त स्थले पि निर्णयः भवितुम् अर्हति। कुत्र? घटः मया दृष्टः। अत्र एकत्वं घटे प्रकारतया भासते खलु। तर्हि यदि एकवचन संज्ञक तिप एव संख्याबोधकत्वं स्यात् सुप्रत्ययान्त प्रयोग स्थलेपि तर्हि देवदत्तेन घटः दृष्टः इत्यादि स्थले एकवचन संज्ञक तिङ् प्रत्ययस्य अभावेन अथ च एकवचन संज्ञक सुप्रत्ययस्य सत्वेन घटे प्रकारतया भासमाना एकत्व संख्या स्वर्थ एव इत्येव अंगीकार्यम्। तिङर्थः एकत्व संख्या इति अंगीकर्तुं न शक्यते यतो हि तत्र तिङः प्रयोग एव नास्ति। तस्मात् देवदत्तेन घटः दृश्यते अत्रापि घट इत्यत्र या प्रथमा विभक्ति वर्तते सा प्रथमा विभक्तिः प्रातिपदिकार्थे एव अंगीकरणीया। यतो हि यः अर्थः प्रत्ययेन उच्यते सः अर्थः प्रातिपदिकार्थान्तर्गतः एवञ्च प्रातिपदिकार्थे प्रथमा विभक्तिः भवति। अत्र दृष्टः इत्यत्र तेन कर्मणः उक्तत्वात् कर्म अपि प्रातिपदिकार्थान्तर्गत एव वर्तते इति कृत्वा कर्मबोधकात् घट शब्दात् प्रातिपदिकार्थे अर्थात उक्ते कर्मणि प्रथमा। अतएव अस्माकं सिद्धान्ते उक्ते सर्वत्र प्रथमा इति उच्यते खलु। यतो हि यः अर्थः तिङ्कृत् तद्धित समासैः उक्तः सः अर्थः प्रातिपदिकार्थान्तर्गतः प्रातिपदिकार्थे च प्रथमा विभक्तिः एव भवति। तर्हि अत्रापि सुविभक्तिः प्रातिपदिकार्थे वर्तते। तर्हि स्वर्थ संख्या एकत्वम् अस्ति। तदेव एकत्वं स्वप्रकृत्यर्थे प्रकारतया भासते। एवं खलु। तर्हि संख्या चैव तथा तिङाम् इत्यत्र संख्यापदम् एकत्वातिरिक्त संख्यापरम् अस्मिन्नये। यतो हि एकत्व संख्या तिङ् प्रत्ययस्य अर्थः न वर्तते अपितु एकत्व संख्या सुप्रत्ययस्य अर्थ एव वर्तते। तिङ् प्रत्ययस्य अर्थः एकत्व संख्या नास्ति। तस्मात् संख्या चैव तथा तिङाम् इत्यत्र तिङ् इत्यत्र ति इत्येतद् अतिरिक्तत्वेन संकोचः
संख्या पदार्थे च एकत्वातिरिक्तत्वेन संकोचः अस्मिन्नये येषां निष्कर्षानुसारिणां मते सुप्रत्ययस्यैव एकत्व रूप संख्यार्थकत्वं वर्तते तिङ् प्रत्ययस्य नास्ति तेषान्नये तिङ् पदम् एकवचन संज्ञक टिप् प्रत्ययातिरिक्त परम् एवञ्च संख्यापदम् एकत्वातिरिक्त संख्या परम् एवं खलु तर्हि सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङाम् अवगतम् प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा अत्र विभक्ति विधायकानां सर्वेषां सूत्राणां नियमार्थत्वं भवति यानि यानि विभक्ति विधायकानि सूत्राणि वर्तन्ते तानि सर्वाण्यपि सूत्राणि नियमार्थानि भवन्ति नियामकानि भवन्ति कथं नियमः कदा भवति सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते इति नियमः अस्ति खलु नियमः इत्युक्ते कदा नियमः तदा उच्यते एतादृश स्थले नियमः इदानीं कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिः विधीयते खलु सा च द्वितीया सुवौजस् इति सूत्रेणैव सिद्धा वर्तते अतः सिद्धे सति द्वितीया विभक्तेः विधानं सुऔजस् इति सूत्रेणैव सिद्धं वर्तते तस्याः द्वितीयायाः विधानाय एव कर्मणि द्वितीया इति सूत्रस्य आरम्भः अतः सिद्धे सति आरभमाणः कर्मणि द्वितीया इति विधिः नियमाय कल्प्यते इदम् एकं द्वितीयं वर्तते यत् नियमार्थत्वमस्ति द्वितीयं कर्मणि द्वितीया इति सूत्रस्य उद्देश्याकांक्षायां सुऔजस् इति सूत्रे एक वाक्यता भवति यतो हि कर्मणि द्वितीया प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा कर्तृकरणयोस् तृतीया इत्यादिषु प्रातिपदिकाधिकारः न वर्तते तर्हि सूत्रजन्यः यः प्राथमिकः बोधः तस्मिन् बोधे उद्देश्याकांक्षा नितरां वर्तते यतो हि कर्मणि द्वितीया इत्यस्मात् सूत्रात् कीदृशः बोधः भवति कर्मण्यर्थे द्वितीया विभक्तिः भवति अयमेव प्राथमिकः बोधः तर्हि एतादृशे बोधे उदितेपि कस्मात् द्वितीया भवति इति अवध्याकांक्षा वर्तते खलु अवध्याकांक्षायां यद्यपि प्रत्ययः परश्च अस्य सूत्रस्य उपस्थितौ प्रकृतेः आक्षेपः कर्तुं शक्यते परत्वञ्च अवध्यं से नित्य सापेक्षं वर्तते द्वितीया प्रत्यय संज्ञा प्रत्ययस्यैव द्वितीया संज्ञा वर्तते प्राचीनानां प्रथमा सुऔजस् इति प्रथमा औट्सस् इति द्वितीया तर्हि द्वितीया संज्ञा कस्य अस्ति प्रत्ययस्य प्राचीनानान्नये तामेव संज्ञाम् आदाय अत्र पाणिनीयतन्त्रे व्यवहारः कृतो वर्तते तर्हि इदानीं द्वितीया यदि प्रत्ययः भवति चेत् सः परः भवति एवं खलु परः भवति चेत् अवध्याकांक्षायां प्रकृतेः आक्षेपः कर्तुं शक्यते किन्तु सा प्रकृतिः अपि का यतो हि प्रकृतेः अपि चातुर्विध्यं व्याकरणशास्त्रे दृष्टं वर्तते क्वचित् सुबन्तं प्रकृतितया आश्रियते क्वचित् तिङन्तं प्रकृतितया आश्रियते क्वचित् प्रातिपदिकं
प्रकृतितया आश्रियते, क्वचित् धातुः प्रकृतितया आश्रियते। आश्रियते न वा? यत्र तिङश्च इत्यनेन तिङन्तात् तर प्रत्ययः तम प्रत्ययः, तत्र तम प्रत्ययस्य तर प्रत्ययस्य वा विजयते तमाम विजयते तमाम इत्यादि स्थले तम प्रत्ययस्य प्रकृतिः तिङन्तम् अस्ति। सुबन्तात् तद्धितोत्पत्तिः, सुबन्तात् सार्थक तद्धितोत्पत्तिः इति सिद्धान्तः अस्ति खलु। तर्हि सार्थक तद्धित प्रत्ययस्य प्रकृतिः सुबन्तं भवति। तर्हि सुबन्तमपि प्रकृतितया गृहीतम्। एवमेव तिप्तश्चि इति सूत्रे धातोः इत्यस्य अधिकारः वर्तते खलु। तर्हि धातोः तिवादयः प्रत्ययाः भवन्ति। तर्हि तिवादि प्रत्ययानां प्रकृतिः धातुः वर्तते। सुऔजस् इति सूत्रे ञाप् प्रातिपदिकात् इत्यधिक्रियते खलु। तर्हि स्वादि प्रत्ययानां प्रकृतिः प्रातिपदिकम् अस्ति। अन्येषामपि प्रत्ययानां प्रकृतिः प्रातिपदिकं वर्तते। केवलं स्वादि प्रत्ययानां प्रकृतिः प्रातिपदिकं, तर प्रत्ययस्य तम प्रत्ययस्य प्रकृतिः तिङन्तं, तद्धित प्रत्ययस्य प्रकृतिः सुबन्तम् इति अहं न वच्मि। किन्तु इदानीं प्रकृतयः चतस्र एव वर्तन्ते। चतस्रिषु प्रकृतिषु मध्ये एव क्वचित् प्रातिपदिकं प्रकृतितया गृह्यते, क्वचित् धातुः प्रकृतितया गृह्यते, क्वचित् तिङन्तं, क्वचित् सुबन्तम्। एतासु चतस्रिषु प्रकृतिषु मध्ये एव अन्यतमा प्रकृतिः व्याकरण शास्त्रे आश्रियते अस्ति न वा? अतएव स्त्री प्रत्ययानां प्रातिपदिक प्रकृतित्वेपि इदानीं प्रकृतेः संख्याधिक्यं न भवति। संख्या इदानीं प्रकृतीनां संख्या कियती वर्तते? चतस्र एव संख्याः वर्तन्ते खलु। तर्हि सुप्रत्ययस्य प्रकृतिः प्रातिपदिकं, ताप् प्रत्ययस्यापि प्रकृतिः प्रातिपदिकं। तर्हि चतस्रः या प्रकृतयः वर्तन्ते, एतासु प्रकृतिषु मध्ये एव एका प्रकृतिः ताप् प्रत्ययस्य प्रकृतिः भवति खलु। अतः ताप् प्रत्ययस्य प्रातिपदिकोद्देश्यकत्वेपि प्रकृतीनां संख्या न वर्धते। प्रकृतीनां संख्या चतस्र एव वर्तन्ते, ततः अधिक संख्या प्रकृतीनां न वर्तते। एवं खलु। तर्हि अत्रापि यदि द्वितीया भवति, स च द्वितीया प्रत्यय संज्ञकः, प्रत्ययः परश्चैत्यनेन पर एव द्वितीया भवति इत्यर्थे बोधितेपि प्रकृतेः आक्षेपः कर्तुं शक्यते प्राथमिक बोधे। किन्तु सा च प्रकृतिः किं रूपा? प्रातिपदिक रूपा, तिङन्त रूपा, सुबन्त रूपा, धातु रूपा वा इति निर्णयः एतावत् पर्यन्तं न जातः वर्तते। इति कृत्वा स्वोद्देश्य निर्धारणाय कर्मणि द्वितीया इत्यादि शास्त्राणां सुऔजस् इति शास्त्रे एकवाक्यता भवति। अवगतम्? तर्हि कर्मणि द्वितीया इति सूत्रस्य नियमार्थत्वं वर्तते। नियमार्थत्वं कथमस्ति? सिद्धे सति आरभमाणत्वात् कर्मणि द्वितीया इत्यादि शास्त्राणां नियमार्थत्वं। वासुदेव जी अस्ति न वा? तथा च नियमार्थत्वे कर्मणि द्वितीया इति सूत्रस्य एकवाक्यता भवति। कुत्र? सूत्रे। एकवाक्यतायाः कारणद्वयम्। एकम् इदं कारणं वर्तते यत् यावत् पर्यन्तम् एकवाक्यता न भवति तावत् पर्यन्तं स्वोद्देश्यस्य निर्णयः न भवति। प्राथमिक बोधे कथंचित्
यद उद्देश्यम भासते तद उद्देश्यम विशिष्य द्वितीया विभक्ते प्रकृति ही भवितुम न अर्हति। प्रकृतित्वेन उद्देश्यता तो न वर्तते द्वितीया विभक्ते द्वितीया विभक्ते प्रातिपदिकत्वेन उद्देश्यता इत्युक्ते द्वितीया विभक्ति ही प्रातिपदिकम एव उद्दिश्य विहिता भवति। केवलं प्रकृतिम उद्दिश्य प्रकृति सामान्यं वा उद्दिश्य द्वितीया विभक्ति ही न विधीयते एवं खलु। तर्हि प्रकृति विशेषस्य लाभः तावत्पर्यन्तं न संभवति यावत्पर्यन्तं कर्मणि द्वितीया इति सूत्रस्य सुऔजस् इति सूत्रे एकवाक्यता न भवेत्। यदा एकवाक्यता भवति तर्हि सुऔजस् सूत्रे अनेके महान्तः पदार्थाः पूर्वतः एव उपस्थिताः सन्ति। प्रत्ययः परश्च द्वेकयोर् द्विवचन नैकवचने बहुषु बहुवचनम प्रत्ययः परश्च ज्ञात प्रातिपदिकात् एते पदार्थाः उपस्थिताः पूर्वतः सन्ति। तर्हि तेन पदार्थेन सह अन्वयं लब्ध्वा कर्मणि द्वितीया इति शास्त्रस्य लक्ष्य संस्कारक वाक्यार्थबोधः भवति। स एव महावाक्यार्थबोधः इति कथ्यते। इदानीं कर्मणि द्वितीया इति शास्त्रस्य यदा नियमार्थत्वं वर्तते तदा नियमः द्विविधः भवति। प्रत्यय नियमः अर्थ नियमश्च। नियमः कतिविधः? द्विविधः। प्रत्यय नियमः अर्थ नियमश्च। प्रत्यय नियमः अपि द्विविधः। प्रकृति सापेक्षः प्रत्यय नियमः अपि द्विविधः। सामान्यापेक्षः नियमः एवञ्च प्रकृति विशेष सापेक्षः नियमः। प्रत्यय नियमः अपि द्विविधः। सामान्यापेक्षः इति एकः, विशेषापेक्षः इति द्वितीयः। तर्हि आदौ कथं प्रत्यय नियमः कथं अर्थ नियमः भवति इति ज्ञापयित्वा प्रत्यय नियमस्य द्वैविध्यं ज्ञापयिष्यामि। सामान्यापेक्षः प्रत्यय नियमः, विशेषापेक्षः प्रत्यय नियमः। तर्हि नियम विषये यतो एवकारः ततो विपरीत नियमः। यतः एवकारः ततः विपरीत नियमः। तर्हि यदा प्रत्यय बोधक पदानन्तरम् एवकारः योज्यते तदा अर्थ नियमः भवति। अर्थबोधक पदानन्तरं यदा एवकारः योज्यते तदा प्रत्यय नियमः भवति। एवं खलु। तर्हि यतः एवकारः ततो विपरीत नियमः। तर्हि प्रत्यय बोधक शब्दानन्तरं यदि एवकारः योज्यते तदा अर्थ नियमः। अर्थबोधक शब्दानन्तरं यदि एवकारः योज्यते चेत् प्रत्यय नियमः। तर्हि इदानीं कर्मणि द्वितीया इति सूत्रस्य नियमार्थत्वमस्ति। नियमस्थले नियममहिम्नैव एवकारः आयाति। एवकारस्य क्वचित् अथवा कस्माच्चित् सूत्रात् अनुवृत्तिर्न भवति। नियमवशादेव। नियमो नाम व्यावृत्तिः। तर्हि नियमस्य फलं वर्तते व्यावृत्तिः। नियम शब्देन अत्र शास्त्रे व्याकरण शास्त्रे परिसंख्या विधेः एव ग्रहणमस्ति। नियम विधेः ग्रहणं नास्ति। नियम विधि इत्युक्ते अप्राप्तांश फलको विधिः नियम विधिः। नियम विधि इत्युक्ते अप्राप्तांश फलको विधिः नियम विधिः। यथा गृहीन अवहन्ति। उत्तम जी बोल नहीं रहे हैं आप।
हाँ क्या व्रीहीन अवहन्ति इति नियम विधि वर्तते। तर्हि सः नियम विधि अत्र न विवक्षितः यतोहि ताद् नियम विधौ किं भवति इत्युक्ते विधेः त्रैविध्यं वर्तते अपूर्व विधिः नियम विधिः परिसंख्या विधिः। परिसंख्या विधिरेव अत्र व्याकरण शास्त्रे नियम पदेन उच्यते, नियम विधिः नियम पदेन नोच्यते। कथम तर्हि उच्यते नियम विधि कुत्र भवति व्रीहीन् अवहन्ति इत्यत्र नियम विधिः। अस्मिन् स्थले पुष विमोकार्थं व्रीहेः अवहननमपि प्राप्तं वर्तते एवञ्च नख विदलनमपि प्राप्तं वर्तते। तर्हि यस्मिन् क्षणे नख विदलनं प्राप्तमस्ति तस्मिन् क्षणे अवहननं न प्राप्तं वर्तते। यस्मिन् क्षणे अवहननं प्राप्तमस्ति तस्मिन् क्षणे नख विदलनं न प्राप्तमस्ति। इदं तात्पर्यं यत् यजमानेन एककालावच्छेदेन अवहननं नख विदलनं च कर्तुम् अशक्यम्। यतोहि यजमानः वर्तते खलु, नख विदलनमपि एवं करिष्यति, अवहननमपि एवं करिष्यति। यजमानस्य पार्श्वे द्वौ एव हस्तौ स्तः, स तु विष्णुः न वर्तते खलु, चतुर्भुजः नास्ति। प्रलय जी, चतुर्भुजः सः न वर्तते, सः द्विभुजः वर्तते। तर्हि एककालावच्छेदेन यज्ञे अवहननम् तत्कालावच्छेदेनैव नख विदलनम् इति कर्तुं न अर्हति। अतः यस्मिन् काले नख विदलनेन तुष विमोकः प्राप्तः तत्कालावच्छेदेन अवहननेन नख विदलनं न प्राप्तमस्ति। अतः विधि नियम विधि स्थले किं दृष्टं पाक्षिक प्राप्तिः पाक्षिका प्राप्तिः पाक्षिक प्राप्तिरपि अस्ति। इत्युक्ते एकस्मिन् पक्षे एव प्राप्नोति, यस्मिन् पक्षे एकं साधनं प्राप्तं वर्तते तस्मिन् पक्षे अपरं साधनम् अप्राप्तम् अस्ति इति कृत्वा इस पाठ के विषय में गुरुजी ने कहा कि ठीक से बोलना, बच्चों को जो है विधि बिल्कुल नियम विधि अच्छी तरह जो है प्रसिद्ध नियमस् तत्र नियमः प्रकृतेषु वा, ये अंश बिल्कुल ठीक ठीक समझ में आ जाए। अतः विस्तारेण मया भवन्तः बोध्यन्ते। यदि जानन्तः सन्ति चेत् अमुम् अंशं त्यक्त्वापि अग्रे गन्तुं शक्नुमः। न वक्तव्यम्? तर्हि नियम विधि स्थले एकः अंशः यस्मिन् पक्षे प्राप्तः तस्मिन् पक्षे अपरस्य अंशस्य अभावः प्राप्तः अस्ति न वा? तर्हि पाक्षिक प्राप्तिः पाक्षिक अप्राप्तिः भवति खलु। कुत्र? व्रीहीन् अवहन्ति इत्यादि नियम विधि स्थले। अतएव विधिरत्यन्तमप्राप्तौ नियमः पाक्षिके सति। विधिरत्यन्तमप्राप्तः नियमः पाक्षिके सति। तर्हि पाक्षिकी यथा प्राप्तिः वर्तते तदवत् पाक्षिकी अप्राप्तिरपि अस्ति नियम विधि स्थले। परिसंख्या स्थले तु तथा न वर्तते। यतोहि परिसंख्या स्थले एक कालावच्छेदेन उभयोः प्राप्तिः भवति। पंच पंच नखाः भक्ष्या परिसंख्या विधि अस्ति खलु। तर्हि
यत्कालावच्छेदेन पंचनख विशिष्टस्य मांसभक्षणं प्राप्तं तत्कालावच्छेदेन पंचनखेतर जन्तूनामपि मांसभक्षणं प्राप्तमेव अस्ति, प्राप्तमस्ति न वा? अतः परिसंख्या विधौ पाक्षिक अप्राप्तिः न भवति। तर्हि व्याकरण शास्त्रे परिसंख्या विधिरेव नियम विधिपदेन उच्यते। नियमस्य प्रसिद्धम् उदाहरणमस्ति अर्थवत् कृत्तद्धित समासाश्च। एवञ्च समासस्य वाक्यस्य च प्रातिपदिक संज्ञा अर्थवत् सूत्रेण प्राप्ता अस्ति खलु। समासेनापि समासस्य प्रातिपदिक संज्ञा प्राप्ता खलु। तर्हि समास ग्रहणं नियमार्थं भवति। अत्र समास विधिः परिसंख्या विधिः वर्तते। तर्हि राजन्नस् पुरुषु इत्यस्य यत्कालावच्छेदेन समासत्वात् प्रातिपदिक संज्ञा कृत्तद्धित समासाश्च इति सूत्रेण प्राप्ता वर्तते। तत्कालावच्छेदेन अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा प्राप्ता अस्ति न वा? प्राप्ता वर्तते। अतः पाक्षिका प्राप्तिः न वर्तते, न वा पाक्षिक प्राप्तिः अस्ति। पाक्षिका प्राप्तिः अपि नास्ति, पाक्षिक प्राप्तिरपि नास्ति। तर्हि एककालावच्छेदेन यत्र द्वयोः प्राप्तिः, तयोर्मध्ये एकस्य व्यावृत्तिः करणीया वर्तते। तादृशस्थले परिसंख्या विधिः अङ्गीक्रियते। तर्हि अत्र समास ग्रहणं नियमार्थं वर्तते खलु। अत्र नियमः अस्ति इति नियम शरीरं वर्तते, व्यावृत्तिः वर्तते तेन वाक्यस्य न इति व्यावृत्तिः वर्तते। तदवत् अत्रापि कर्मणि द्वितीया इत्यत्र नियम विधि अस्ति खलु। नियम इत्युक्ते परिसंख्या विधिः। यतोहि यदि प्रातिपदिका सुऔजस् इति सूत्रेण सर्वा विभक्तयः प्राप्ताः, एवं खलु, सर्वा विभक्तयः प्राप्ताः, तर्हि कर्मणि द्वितीया इति सूत्रस्य प्रवृत्तेः प्राक् द्वितीया विभक्तेः प्राप्तिः अस्ति न वा? यदा कर्मणि द्वितीया इति सूत्रस्य प्रवृत्तिः यदा भवति तदानीमपि सुऔजस् सूत्रेण विभक्तयः प्राप्ता न वा? प्राप्ताः वर्तन्ते। अतः प्राप्तासु विभक्तिषु मध्ये द्वितीया विभक्तेः अतिरिक्त विभक्तेः व्यावृत्तिः अपेक्षिता अस्ति। एवं खलु, नियमेन व्यावृत्तिः करणीया खलु। तर्हि नियमेन कस्य व्यावृत्तिः? यदा प्रत्यय नियमः आश्रियते तदा कर्मण्येव प्रत्यय नियमः आश्रियते तदा कर्मण्येव द्वितीया। तर्हि कस्य व्यावृत्तिः? अर्थान्तरस्य व्यावृत्तिः। यदा प्रत्यय अर्थ नियमः अंगीक्रियते कर्मणि द्वितीयैव तदा द्वितीयेतर विभक्तेः व्यावृत्तिः इति नियमस्य फलं वर्तते। एवं खलु। तर्हि फलदृष्ट्या परिसंख्या विधिः नियम विधिश्च एकत्वं भजते। परिसंख्या विधौ अपि फलं वर्तते व्यावृत्तिः, नियम विधौ अपि फलं वर्तते व्यावृत्तिः। तर्हि व्यावृत्तिः उभयत्रापि अपेक्षिता वर्तते। नियम विधौ अपि व्यावृत्तिः वर्तते, परिसंख्या विधौ अपि व्यावृत्तिः फलत्वेन अपेक्षिता वर्तते। इति कृत्वा फलदृष्ट्या उभयोः विध्योः ऐक्यं वर्तते, किन्तु स्वरूपे भेदः अस्ति। परिसंख्या विधेः स्वरूपम् अन्यद् वर्तते, नियम विधेः स्वरूपम् अन्यद् वर्तते। अयं सर्वोपि विषयः अन्यत्र मीमांसा दर्शने वेदांत दर्शने च प्रतिपादितः अस्ति। तर्हि अत्र केवलं एतावान् एव सम्बन्धः वर्तते यत् परिसंख्या विधिरेव
व्याकरण शास्त्रे नियम विधि शब्देन उच्यते। अतएव परिभाषेन्दुशेखरे विधि नियम संभवे विधिरेव ज्यायान इति परिभाषा आगता। यदि नियम शब्देन मीमांसकाभिप्रेतस्य नियम विधेरेव व्याकरण शास्त्रे ग्रहणं स्यात् तर्हि विधि नियम संभवे विधि नियम संभवे विधिरेव ज्यायान अस्याः परिभाषायाः आनर्थक्यं स्यात्। कुतः? इदानीं विधि नियम संभवे विधेः ज्यायस्त्वं कुतः बोध्यते? यतोहि नियम विधौ दोषाः वर्तन्ते। अश्रुतार्थ परिकल्पना, श्रुतार्थ हानि एवंच ऋषि वचने अप्रामाण्यम इति नियम विधि पक्षे। तर्हि दोषाः कुतः? इदानीं यदा नियमः क्रियते खलु, अर्थवत् सूत्रे नियमः कृतः, इदानीम् अश्रुतार्थस्य कल्पनं करणीयम्। समासातिरिक्तस्य अर्थवत् शब्द स्वरूपस्य प्रातिपदिक संज्ञा भवति। एवं खलु? समासातिरिक्तस्य अर्थवत् शब्दस्य प्रातिपदिक संज्ञा वर्तते। अयं भागः सूत्रघटक केनचित् पदेन उपस्थाप्यः न वर्तते। तर्हि अश्रुतार्थस्य कल्पना करणीया, श्रुतार्थस्य त्यागः बाधः करणीयः। अर्थवत् शब्द स्वरूपस्य प्रातिपदिक संज्ञा भवति खलु, तेन राजन्ngस् पुरुषु इत्यस्यापि प्रातिपदिक संज्ञा प्राप्ता खलु। इदानीम् अर्थवत्वेन राजन्ngस् पुरुषु इत्यस्य प्राप्तायाः प्रातिपदिक संज्ञायाः बाधः करणीयः भवति न वा? तर्हि अश्रुतार्थ कल्पनं, श्रुतार्थ बाधः एवंच ऋषि वचने अप्रामाण्यम्। अर्थवत् इति सूत्रस्य अर्थः यदा आलोच्यते तदा समासस्य प्रातिपदिक संज्ञा भवति इति ऋषेः तात्पर्यं ज्ञायते। यदा नियमार्थत्वं भवति तदा न भवति इति तात्पर्यम् अवज्ञायते न वा? तथा सति एते दोषाः भवन्ति। अपूर्व विधौ तु एते दोषाः न वर्तन्ते। तर्हि कस्यचित् विधेः नियमार्थत्वमपि संभवति, कस्यचित् विधेः विधित्वमपि संभवति, अपूर्व विधित्वं संभवति। तदा तस्य विधेः अपूर्व विधित्वमेव अंगीकार्यं, नियमार्थत्वं न अंगीकार्यं। यथा स्मर्यते उदाहरणम्? उदाहरणं किम् अस्ति? उत्तम जी, उदाहरणं स्मर्यते? यस्य हलः, यस्य हलः इति सूत्र देखल यस्य हलः अयं विधिः वर्तते खलु। अस्य सूत्रस्य कः अर्थः? हलः परस्य य अ इति संघातस्य लोपः स्यात् आर्धधातुके, अयमेव अर्थः वर्तते खलु। तर्हि यस्य हलः इति सूत्रे अतो लोपः इत्यस्मात् सूत्रात् यदा अतः इत्यस्य अनुवृत्तिः तदा यस्य हलः इत्यस्य नियमार्थत्वं भवति। कुतः? हलः परस्य अतः लोप विधानार्थं यस्य हलः इति सूत्रस्य प्रवृत्ति स्यात् खलु आर्धातुके परतः। तदानीम् अतो लोपः आर्धातुकोपदेश काले यददन्तं तस्य अकारस्य लोपः स्यात् आर्धातुके इत्यर्थकेन अतो लोपः इति सूत्रेण अकारस्य लोपः प्राप्तः अस्ति न वा? प्राप्तः वर्तते। तर्हि
यस्य हलः इति सूत्रे अतः इत्यस्य यदा निवृत्तिः क्रियते तदानीं सूत्रार्थः भिद्यते। हलः परस्य य शब्दावयवस्य अतः लोपः स्यात् आर्धातुके भवति खलु। तर्हि इदानीं हलः परस्य य शब्दावयवस्य अकारस्य लोपः अतो लोपः इति सूत्रेणैव सिद्धः। तस्यैव लोप विधानार्थं यस्य हलः इति सूत्रस्य प्रवृत्तिः वर्तते। तर्हि यस्य हलः इति सूत्रे अतो लोपः इत्यस्मात् सूत्रात् अतः इत्यस्य अनुवृत्ति पक्षे यस्य हलः इति सूत्रस्य नियमार्थत्वं भवति। सिद्धे सति अतो लोपः इति सूत्रेण अकार लोपे सिद्धे सति आरभमाणः विधिः यस्य हलः इति विधिः एवं खलु। तस्य विधेः नियमार्थत्वं। यदा अतः इत्यस्य अनुवृत्तिः न क्रियते तदा हलः परस्य यस्य, तर्हि यच अच इत्यनयोः समाहारः यम्, तस्य यस्य, यच अच इत्यनयोः समाहारः तस्य यस्य, तर्हि य अ इति संघातस्य लोपः। तदा यदा यस्य हलः इति सूत्रे अतः इत्यस्य अनुवृत्तिः न क्रियते तदानीं य अ इति संघातस्य लोपः। य अ इति संघातस्य लोपस्तु केनचित् अन्येन प्रमाणान्तरेण न प्राप्तः इति कृत्वा अपूर्व फलकः यस्य हलः इति विधिः भवति। अतः अयं विधिः अपूर्व विधिरेव भवति। तर्हि विधि नियम संभवे विधिरेव ज्यायान्। यस्य हलः अयम् अपूर्व विधि एव अस्ति, नियम विधिः न वर्तते। अतः यस्य हलः इति सूत्रे अतः इत्यस्य अनुवृत्ति न कार्या इति भाष्यकारैः निर्णीतं वर्तते एवं खलु। तर्हि नियम विधेः परित्यागे ये दोषाः प्रतिपादिताः ते दोषाः परिसंख्या विधेः नियम शब्देन ग्रहणे एव संगच्छन्ते। अन्यथा दोष प्रतिपादनम आचार्य नागेश भट्टानां भाष्यकाराणां च असंगतं स्यात् एवं खलु। तस्मात् परिसंख्या विधिरेव नियम विधि शब्देन अत्र व्याकरण शास्त्रे उच्यते। तर्हि कर्मणि द्वितीया इति सूत्रस्य नियमार्थत्वम् अस्ति। नियम पदेन परिसंख्या विधिः मनसि स्थापनीयं, वक्तव्यं नियम विधिः, नियम विधि किन्तु परिसंख्या अस्ति इति मनसि स्थापनीयम्। अत्र कर्मणि द्वितीया इति सूत्रस्य नियमार्थत्वं वर्तते चेत् परिसंख्या विधेः नियम विधेः वा फलं किम् अस्ति? अन्य इतर व्यावृत्तिः फलम्। इतर व्यावृत्ति रूप फलस्य सिद्धि यथा स्यात् तदर्थं नियम वसादेव एवकारः अत्र अध्याह्रियते। तस्य एवकारस्य योगः यदि अर्थबोधक शब्दोत्तरम् एवकारस्य योगः भवति तर्हि कर्मणि द्वितीया इति सूत्रे अर्थबोधकः शब्दः कः वर्तते? तर्हि तदनन्तरं यदि एवकारस्य योगः सम्बन्धः तदा प्रत्यय नियमः। यतो एवकारः ततो विपरीत नियमः तदा प्रत्यय नियमः। यदि प्रत्यय बोधक शब्दोत्तरम एवकारः योज्यते तदा अर्थ नियमः। कर्मणि द्वितीयैव अयं कः नियमः? कर्मण्येव द्वितीया अयं कः नियमः? प्रत्यय नियमः। तर्हि प्रसिद्ध नियमस्तत्र, तत्र भाष्ये नियमः प्रसिद्धः। कः नियमः? अर्थ नियमः प्रत्यय नियमश्च एवं खलु। अर्थ नियमः प्रत्यय नियमश्च। इदानीं प्रत्यय नियमः अपि द्विविधः उक्तः खलु। सामान्यापेक्षः
विशेषापेक्षश्च तर्हि प्रत्यय नियम पक्षे प्रत्यये अर्थांतर संबंधा भावः बोध्यते खलु द्वितीया विभक्तौ अर्थ कर्मातिरिक्तं यत् अर्थांतरं वर्तते करणादि रूपं तत्संबंधा भावः बोध्यते अर्थात इतर व्यावृत्ति इत्युक्ते इदानीम् इतरस्य व्यावृत्तिः क्रियते खलु तर्हि प्रत्यय नियम पक्षे कस्य व्यावृत्तिः प्रत्ययस्य तर्हि इदानीं करणबोधकः प्रत्ययः कः अस्ति टा भ्याम भिस् तर्हि इदानीं द्वितीया विभक्तौ अर्थांतरस्य इत्युक्ते कर्मातिरिक्तम् अर्थांतरं वर्तते करणादि रूपम् अर्थांतरं तस्य संबंधा भावः बोधितः भवति न वा द्वितीया विभक्तौ भवति खलु तर्हि कर्मातिरिक्त अर्थांतरा भावः यदि बोध्येत तदा सामान्यापेक्षः नियमः इदानीं कर्मातिरिक्तम् अर्थांतरं यथा करणं भवति तद्वत् संप्रदानम् अपादानम् अधिकरणम् इति सामान्यतया एते सर्वेपि अर्थाः संगृहीताः भवन्ति तर्हि प्रत्यय नियमः द्विविधः सामान्यापेक्षः अथ च विशेषापेक्षः विशेषापेक्षः कदा भवति यदा अर्थविशेषस्य संबंधः संबंधाभावः द्वितीयायां बोध्यते तदा विशेषापेक्षः भवति तर्हि कर्मण्येव द्वितीया इति प्रत्यय नियमः वर्तते अयं प्रत्यय नियमः द्विविधः सामान्यापेक्षः अथ च विशेषापेक्षः सामान्यापेक्षः कदा स्यात् यदा कर्मातिरिक्तार्थ संबंधा भावः यदि द्वितीयायां बोधितायां भवति तदा सामान्यापेक्षः कर्मातिरिक्त अर्थ विशेष संबंधा भावः यदा द्वितीयायां बोधितः भवति तदा विशेषापेक्षः तर्हि प्रत्यय नियमः अपि द्विविधः सामान्यापेक्षः प्रत्यय नियमः विशेषापेक्षः प्रत्यय नियमः तर्हि प्रसिद्ध नियमस्तत्र नियमस्तु द्विविधः एव प्रसिद्धः अर्थ नियमः प्रत्यय नियमः एवं खलु प्रसिद्ध नियमस्तत्र नियमः प्रकृतेषु वा नियमः प्रकृतेषु वा इत्युक्ते यदा सामान्यापेक्षः प्रत्यय नियमः अंगीक्रियते इदमेकम् अर्थ नियम पक्षे प्रत्यय नियम पक्षे च भाष्यकाराणां प्रत्यय नियम पक्ष स्वीकारे एव नैर्भर्यं वर्तते अर्थ नियम पक्ष स्वीकारे नैर्भर्यं नास्ति प्रत्यय नियम पक्ष स्वीकारे एव नैर्भर्यं वर्तते यतो हि अर्थ नियम स्वीकारे प्रौढ़ मनोरमायाः कारक प्रकरणं कैः अधीतम् अत्र तत् अनुभव कथनं भवति खलु तत्र मया दृष्टं यत् प्रौढ़ मनोरमायाः कारक प्रकरणस्य विद्वद्भिः अत्र अध्यापनं कारितं वर्तते इति लिखितम् आसीत् प्रौढ़ मनोरमायाः कारक प्रकरणस्य शब्दरत्न भैरवी व्याख्या सहितायाः प्रौढ़ मनोरमायाः अध्यापनम् अत्र अभवत् एवञ्च शक्ति निर्णयः अथ च एक भूषण सारस्य शक्ति निर्णयः नामार्थ निर्णयोपि अस्ति सम्भवति क्षम्यता सम्यक् स्फोट प्रकरणस्य च अत्र अध्यापनं जातं वर्तते इति तत्र लिखितम् आसीत् एतदर्थम् अहं पृच्छामि तर्हि अस्तु अहं स्मारयामि अर्थनियम पक्षे अव्ययेभ्यः विभक्त्युत्पत्तिः न स्यात् इति दोषः शब्दरत्नकारैः दत्तः खलु स्मर्यते न स्मर्यते अर्थनियम पक्षे अव्ययेभ्यः विभक्त्युत्पत्तिः न स्यात्
अतः मात्र ग्रहणेन प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे मात्र ग्रहणेन कः नियमः अभिप्रेतः वर्तते? प्रत्यय नियम एव अभिप्रेतः वर्तते, अन्यः नियमः अर्थ नियमः अभिप्रेतः नास्ति इति सिद्धान्तः कृतः वर्तते। एवञ्च इदानीं प्रत्यय नियमाश्रयणेव भाष्यकारस्य नैर्भर्यं वर्तते, अर्थ नियम आश्रयणे नैर्भर्यं नास्ति। प्रत्यय नियमः सामान्यापेक्षः भवतु विशेषापेक्षो वा भवतु, उभयथापि द्वितीयायां कर्मातिरिक्त अर्थ संबंधा भावः एव बोध्यते। एवं खलु अस्यां स्थितौ घटं जानाति इत्यादि स्थले द्वितीया विभक्तेः ज्ञान विषयत्वं यदि अर्थः क्रियते चेत् ज्ञान विषयत्व रूपः अर्थः कर्मातिरिक्तः वर्तते। तत्संबंधाभावः द्वितीयायां शास्त्रेण बोध्यते। यतो हि द्वितीया विभक्तेः यदि ज्ञान विषयत्वेन साकं संबंधः वक्तव्यश्चेत् वाच्यवाचक भाव संबंधः एव वक्तव्यः। वाच्यवाचक भाव संबंधः द्वितीया विभक्तेः ज्ञान विषयत्वेन साकं केनचित् शास्त्रेण न बोधितः वर्तते इति कृत्वा इदानीं नियमेनापि ज्ञान विषयत्वा भावरूप भावस्य अर्थस्य संबंधाभावः द्वितीयायां बोधितः भवति। द्वितीया विभक्तिः ज्ञान विषयत्व रूप संबंधस्य बोधिका न वर्तते। एवञ्च द्वितीया विभक्तेः ज्ञान विषयत्व रूप संबंधा बोधकत्वे निश्चिते यदि तदर्थ बोधनेच्छया द्वितीया विभक्तेः प्रयोगः भवति चेत् इदानीं सः द्वितीयान्त शब्दः असाधु भवति। तादृशस्य द्वितीयान्त शब्दस्य यज्ञे कर्मणि प्रयोगे नान्द्रितं वदेत् इति निषेध विषयता स्यात्। अतएव वृद्धैः नैयायिकैः अपरैः दार्शनिकैश्च न विधौ परः शब्दार्थः इत्युक्ते विधेय बोधक शब्दः अभिधातरिक्त वृत्त्या लक्षणया व्यंजनया वा अर्थं न बोधयति इति अन्य दार्शनिकानाम् आभाणकं वर्तते। वृद्ध नैयायिकानांच विभक्तौ न लक्षणा इति व्यवहारः वर्तते। विभक्तौ यदि लक्षणा स्यात् तथा सति तादृश विभक्ति घटित शब्दस्य असाधुत्वापत्तिः प्रसज्येत। शब्दस्य असाधुत्वे समागते यज्ञे कर्मणि नान्द्रितं वदेत् इति निषेध विषयता स्यात्। एवं खलु इदानीं प्रश्नः स्यात् यत् अस्तु असाधुत्वं भवतु किन्तु यज्ञे कर्मणि तस्य निषेध विषयता भवतु, असाधु शब्दस्य प्रयोगस्य निषेध विषयता यज्ञे कर्मणि भवतु, लोके तु अपभ्रंशेनापि शाब्दबोधः भवति खलु। तर्हि घटं जानाति इत्यादौ घटम् इत्यस्य असाधुत्वेपि असाधुत्वं कथम् आगतम् इति भवद्भिः ज्ञातं न वा? घटं जानाति इत्यादौ द्वितीया विभक्तेः अम् इत्यस्य यदि ज्ञान विषयत्वे लक्षणाङ्गीक्रियते तर्हि लाक्षणिक विभक्ति घटितस्य घटम् इति द्वितीयान्तस्य असाधुत्वापत्तिः। एवं खलु तर्हि तस्य यज्ञे कर्मणि निषेधः भवतु। इदानीम् अत्र तु निषेधः कर्तुं लोके तु निषेधः कर्तुं न शक्यते, यतो हि लोके तु अपभ्रंशेनापि शाब्दबोधः भवति। तर्हि उच्यते न, यद्यपि लोके अपभ्रंशेन शाब्दबोधः भवति, असाधु शब्देन जायमानः शाब्दबोधः व्याकरण शास्त्रेण न निवार्यते, किन्तु
असाधु शब्दानां प्रयोगेन शाब्दबोधस्य जायमानत्वेपि पुण्यस्य प्राप्तिः न भवति। वाचकत्वा विशेषेपि नियमः पुण्य पापयोः पापस्य प्राप्तिः भवति। एवञ्च पापस्य यदा प्राप्तिः भवति तदा सः शब्द प्रयोगकर्ता स्वपापेनैव नङ्क्ष्यति। तस्मात् असाधु शब्दानां प्रयोगः न करणीयः। अयम् अर्थः पस्पसायां भगवता भाष्यकारेणापि ध्वनितः। दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तः न तमर्थमाह। सवाग् वज्रः यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतोपराधः। स दुष्टः शब्दः असाधु शब्दः वज्र यथा वज्रम् अन्यं हिनस्ति तदवत् वज्र रूपः असाधु शब्दः यजमानं शब्द प्रयोगकर्तारं शब्दानुष्ठानकर्तारं शब्द प्रयोग रूपानुष्ठानकर्तारं यजमानं हिनस्ति। तस्मात् असाधु शब्दानां न केवलं यज्ञे कर्मणि एव निषेधः अपितु यज्ञे कर्मणि यदि असाधु शब्दानां प्रयोगः भवति तदर्थं सारस्वतेष्टिः तु वर्तते एव, किन्तु लोकेपि प्रयोगः यदि असाधु शब्दानां क्रियते चेत् पापावाप्तिस्तु भवत्येव। अतः इदानीम् असाधु शब्दानां लोकेपि प्रयोगः निषिद्धः यज्ञे कर्मणिपि प्रयोगः निषिद्धः। तस्मात् घटं जानाति इत्यादौ द्वितीया विभक्तेः ज्ञान विषयत्वे लक्षणायां स्वीकृतायां तद् घटित अं घटित घटम इत्यस्य असाधुत्वापत्तौ तस्य प्रयोग एव न स्यात् लोके अथवा शास्त्रे। अतः तादृशस्य प्रयोगस्य विलयापत्ति एव स्यात्। तस्मात् विभक्तौ लक्षणा न कर्तव्या। अवगतम्? इदानीं पठन्तु, पंक्तिशः पठन्तु। सर्वोपि विषयः मया व्याख्यातः वर्तते, अतः यत्र अवगमनं न भवति तत् वदन्तु, पुनः वक्ष्यामि, किन्तु विषयः मया प्रतिपादितः। अत्र मानम् उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषयतायां लक्षणा इति बहुभाकुलं वदतो नैयायिकादीन् प्रति आह सुपाङ्कर्मेति। अयं भावः सुपाङ्कर्मादयोप्यर्थात् संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा वार्तिक तद्भाष्याभ्यां कर्मादेः वाच्यतायाः तन्नियमस्य च लाभः। तथा हि सोजस्मौट् कर्मणि द्वितीया इति द्वेकैर्द्विवचनैकवचने इत्यादेः लह कर्मणि च लस्य तिप्तझि तान्यैकवचन द्विवचन इत्यादेः एकवाक्यतया कर्मादेः तत्संख्यायाश्च वाच्यता लभ्यते। तथा तन्नियमश्च द्विविधो लभ्यते, द्वितीया कर्मण्येव तृतीया कर्ण एव इत्येवम् आदिः। शब्द नियमः कर्मणि द्वितीया एव कर्णे तृतीया एव इत्येवम् अर्थनियमश्च। उभयथापि सिद्धनियम विरुद्धं लक्षणादिकम् असाधुत्व प्रयोजकम् इति याज्ञे कर्मणि नान्यतं वदेत् इति निषेध विषयो भवत्येव इति स्वेच्छया लक्षणापि विभक्तौ अप्रयोजिका एव। अतएव विभक्तौ न लक्षणा इत्यादि ही नैयायिक वृद्धानां व्यवहारः इति दिक्। एवं खलु? तर्हि विषयः इदानीं सुवर्थ प्रकरणं समाप्तम्। इतः परं यदि भवतां कश्चन प्रश्नः वर्तते, काचित् जिज्ञासा वा वर्तते चेत् वदन्तु। शैकत जी अस्ति? विषयः स्पष्टः वर्तते न वा? उत्तम जी, वासुदेव जी, हाँ वदन्तु। तत्र यदा यदियो व्यापारः धातुवाच्यत्वेन अभिधीयते सः कर्ता इत्यत्र उक्तमस्ति। एवम् आशंका अस्ति, प्रश्नः नास्ति केवलम्। हाँ। एवं तत्र उक्तमस्ति यत् यदि एकस्य धातुवाच्य व्यापाराश्रयत्वेन एकः एव वक्तुं शक्यते,
एवं तर्हि परस्परौ मेषौ अपसरतः इत्यत्र हा तत्र भिन्न क्रियाश्रयत्वात् कर्तृत्वम् उक्तमस्ति। एवं तर्हि तत्र धातुवाच्य व्यापाराश्रयत्वेन एकः एव वक्तुं शक्यते। एवं। तर्हि उभयोः कर्तृत्वं कथं सम्भवति? यत्र देवदत्तः यज्ञदत्तौ गच्छतः एवं खलु तद्वदेव परस्परान् उभौ मेषौ अपसरतः इति प्रयोगः वर्तते खलु। अत्र यदा अस्माभिः बोधः करणीयः तदा द्विवचनान्त बहुवचनान्त स्थले पदानि आवर्त्यैव बोधः करणीयः वर्तते। यतोहि ई शब्दरत्नेऽपि ईदृश स्थले वक्तुः उच्चारणेन वक्तुः तन्त्रेण एक शेषेण वा निर्देशः बोद्धुस्तु आवृत्त्यैव बोधः इत्येव अनुभव सिद्धः इति अस्ति खलु। तर्हि एतादृश स्थले अस्माभिः अपसरतः इति पदस्य आवृत्तिं कृत्वा बोधः करणीयः भवति। अन्यथा सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति न तु वारं वारम्। अत्र निरूपक भेदेन क्रियाभेदः वक्तव्यः खलु, कर्तृभेदेन क्रियाभेदः वक्तव्यः खलु। परस्परान् मेषौ अपसरतः अपसरण क्रियायाः यः कर्ता वर्तते मेषः सः भिन्नः। एकस्मात् मेषात् अपरः मेषः भिन्नः, अस्मात् मेषात् सः मेषः भिन्नः। कारणभेदात्, यतोहि एकस्य मेषस्य यत् कारणं वर्तते तत् कारणं भिद्यते खलु। कारणभेदात् कार्यभेदः वक्तव्यः। अयं यः मेषः वर्तते सः कार्यभूतः, कस्यचित् कारणस्य अयं मेषः कार्यं वर्तते, कारणं च भिद्यते खलु। अतः कारणभेदात् कार्यभेदः। तर्हि कर्तृभूतः मेषः भिन्नः भिन्नः वर्तते, तर्हि क्रियापि भिन्ना भिन्ना एव स्यात् खलु। तर्हि क्रिया यदि भिन्ना वर्तते चेत् इदानीम् अपसरतः इत्यत्र अप उपसर्गपूर्वक श्री धातुना यदा एका क्रिया उक्ता सा क्रिया भिन्ना। पुनः अपरमेषनिष्ठ क्रियायाः अप उपसर्ग पूर्वक श्री धातुः बोधं कारयितुं न शक्नोति। कुतः? सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति न्यायात्। तस्मात् एतादृश स्थले द्विवचन प्रयोग स्थले आवृत्त्यैव अस्माभिः बोधः करणीयो भवति। चैत्रा गच्छति मैत्रश्च गच्छति इति चैत्र मैत्रौ गच्छतः एवं खलु। अतः अत्र कर्तुः भिन्नत्वात् क्रियाभेदोऽपि भवति, एवञ्च आवृत्त्या उभयोः क्रिययोः बोधः जायते। अवगतम्? एवं रीत्या एव यत्र विवक्षातः कारकाणि भवन्ति इत्यत्र स्थाल्याः अपि कर्तृत्वेन विवक्षा भवति, देवदत्तस्यापि तत्रापि क्रियायाः आवृत्त्या एवं बोधः भवति करणीयः एव। यतोहि वाक्ये प्रयुक्तः वाक्ये सकृत् प्रयुक्तः पच धातुः अस्ति खलु। यदा काष्ठानि पचन्ति इति विवक्षा वर्तते तदा काष्ठस्य कर्तृत्वेन विवक्षा अस्ति, तदा अस्माभिः कीदृशं वाक्यं प्रयुज्यते? काष्ठानि पचन्ति इत्येतादृशं वाक्यम् अस्माभिः प्रयुज्यते एवं खलु। युगपत् यदि क्रियते किं किं? देवदत्तः काष्ठम् अग्निः पचन्ति, देवदत्तः काष्ठैः काष्ठस्यापि कर्तृत्वं युगपत् न न न न न तथा युगपद अनेकेषां कर्तृत्व विवक्षा न भवति खलु। मूले एव उक्तमस्ति खलु, एकदा एकस्यैव कर्तृत्व विवक्षा, अनेकेषां कर्तृत्व विवक्षा करणत्व विवक्षा वा न भवति। अतएव द्वितीया सप्तम्यादेः सावकाशत्वम्। अन्यथा अनेकेषां एकदा कर्तृत्व विवक्षा स्यात् तर्हि देवदत्तः
काष्ठैः स्थाल्याम् ओदनं पचति अस्ति खलु। अत्र काष्ठानामपि कर्तृत्व विवक्षा भवति, स्थाल्याः अपि कर्तृत्व विवक्षा भवति, कर्मभूतस्य ओदनस्यापि कर्तृत्व विवक्षा भवति। अतएव त्रयाणामपि कर्तृत्वं भवति। काष्ठानि पचन्ति, स्थाली पचति, ओदनः पच्यते स्वयमेव इति भवति खलु। त्रयाणामपि कर्तृत्व विवक्षा वर्तते। यदि सर्वदा त्रयाणां कर्तृत्व विवक्षा स्यात् तर्हि द्वितीयायाः क्वचिदपि सावकाशत्वं पच धातु प्रयोगे न स्यात्। एवमेव पच धातु प्रयोगे अधिकरणीभूतायाः स्थाल्याः क्वचिदपि अधिकरणत्वं न स्यात्। तथा सति सप्तम्याः निरवकाशत्वम्। एवञ्च पच धातोः प्रयोगे करणीभूतानां काष्ठानां कदाचिदपि करणत्वं न स्यात् इति कृत्वा करणतृतीयायाः निरवकाशत्वम्। तस्मात् एककालावच्छेदेन इत्युक्ते प्रयोगाधिकरण कालावच्छेदेन एकस्यैव कर्तृत्वेन करणत्वेन वा विवक्षा कर्तुं शक्यते। अनेकेषां कर्तृत्वेन करणत्वेन वा विवक्षा कर्तुं न शक्यते। एवं खलु। यथाग्नेर्दाहिका शक्तिः रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। नमः रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागेन समायोजितस्य वैयाकरणभूषणसारस्य सुबर्थ निर्णय संबंधिनः अभ्याससत्रस्य अयं कार्यक्रमः अस्ति। अस्मिन् कार्यक्रमे समुपस्थितानां पूज्यानां संस्कृतदर्शन विभागस्य अध्यक्षानां स्वामी जपसिद्धानंद महाराज पादानां हार्दं स्वागतं व्याहरामि। तथैव अस्य अभ्याससत्रस्य मुख्य प्रवाचकानां श्री गणेश्वरनाथ झा महोदयानाम् अपि अत्र स्वागतं व्याहरामि। पुनः अत्र समुपस्थितानां भवतां समेषामपि अत्र हार्दं स्वागतं व्याहरामि। तत्रादौ स्वामिनः निवेद्यन्ते यत् अभ्याससत्र विषये समाप्तिभाषणं प्रयच्छन्तु। ओं नमो भगवते रामकृष्णाय। अस्माकं महतः प्रमोदस्य अयम् अवसरः विद्वान् डॉक्टर गणेश्वरनाथ झा महोदयः अस्मद्विश्वविद्यालयम् आगम्य अत्र विभागे छात्रान् व्याकरणशास्त्रस्य तत्त्वानि बोधितवान् इति। भगवता श्री रामकृष्ण परमहंसदेवेन गुरुः कः इति यदा विचारः उपस्थाप्यमानः भक्तानां पुरतः तदा इत्थमुदीरितम्। उत्तमगुरुः, मध्यमगुरुः, अधमगुरुः। वस्तुतः तद् वैद्यस्य विषये उक्तम्। उत्तमः वैद्यः, मध्यमः वैद्यः, अधमः वैद्यः,
तथा गुरवः अपि इति भगवता उक्तम्। उत्तमवैद्यः, अधमवैद्यः, मध्यमवैद्यः। अधमवैद्यः इत्युक्ते औषधम् एव इदम् अस्ति इति सूचयति, तत्रैव त्यक्तवान्। रोगिणं तत्रैव अस्तु इदं त्वं स्वीकुरु, इदम् औषधम् इति उक्त्वा प्रेषितवान्। मध्यमः तं पुनः आहूय पृच्छति परस्मिन् दिवसे, किं भोः मया सूचितः यः औषधविशेषः सः किं स्वीकृतः इति प्रक्ष्यति सः। उत्तमः वैद्यः एवं भवति, औषधमानाय्य एनं च उपवेश्य अधुना मत्पुरतः अधुना स्वीकुरु इति सः एवं कारयति। यदि न स्वीकरोति बलात् तस्मिन् औषधं निवेशयति सः, येन सः रोगैः मुक्तः स्यात्। तथा अस्माकम् अत्र प्राप्तः अस्ति उत्तमः विद्वान्, उत्तमः आचार्यः गणेश्वरनाथ झा महोदयः। सः शास्त्राणि एवं बुद्धौ निवेशितवान् अस्ति। किं प्रमाणम्? प्रातःकालीनं यद् अभ्याससत्रं सम्भाषणकौशलविषयं, वस्तुतः स वर्गः आसीत् केवलं प्राथमिकानां कृते, प्रथमकल्पे भवानां कृते, प्रथमवर्षीयाणां द्वितीयवर्षीयाणां छात्राणां। किन्तु वयं तत्र दृष्टवन्तः तृतीयवर्षीयाः अपि स्वयम् अस्माभिः अनुक्ताः गताः, चतुर्थवर्षीयाः केचन गताः, पञ्चमवर्षीयाः अपि स्वयं प्रीत्या अन्त्यं यावत् गतवन्तः। इदमेव प्रमाणं। महोदयस्य व्याख्यानं प्रवर्तते इत्युक्ते कार्यान्तरं विहाय स्वयम् उपतिष्ठन्ते छात्राः इति तस्य यशसः प्रमाणमिदम्। पुनः पुनः महोदयः अत्र आगच्छतु इति निवेदनपुरस्सरं वयं सत्रमिदं समापयामः। विभागपक्षतः अस्माकं मानितविश्वविद्यालयपक्षतश्च शोधपत्रिकाः अपि च किञ्चन पुस्तकम् उपायनरूपेण महोदयाय सम्प्रति दीयते। पूज्यानां स्वामीचरणानाम् उद्बोधनेन समाप्तिभाषणेन च इदं सत्रम् अत्रैव समाप्तं भवति। अन्ते धन्यवादज्ञापनं मया विधीयते। तत्र रामकृष्ण मिशन् विवेकानंद शैक्षणिक शोध संस्थानस्य प्रतिकुलाधिपतीनां पूज्यानां श्रीमदात्मप्रियानंद स्वामी पादानां कृपया एवं भूताः कार्यक्रमाः भवन्ति। तस्मात् आदौ तेभ्यः प्रणामान् विनिवेद्य तेभ्यः धन्यवादान् विज्ञापयामि। पुनः अस्य विश्वविद्यालयस्य सर्वेभ्यः ज्येष्ठेभ्यः स्वामीपादेभ्यः अपि धन्यवादान् विज्ञापयामि। अपि च संस्कृतदर्शन विभागस्य अध्यक्षाणां स्वामीपादानाम् एवं भूतेषु कार्यक्रमेषु रुचिः अस्ति। अतः तैः एवं भूतानां कार्यक्रमाणाम् आयोजनं क्रियते। तस्मात् तान् नमस्कृत्य पुनः पुनः तेभ्यः धन्यवादान् विज्ञापयामि। अपि च अस्य
कार्यक्रमस्य मुख्याः प्रवाचकाः मम मित्राणि आचार्याः गणेश्वरनाथ झा महोदयाः ते केन्द्रीय संस्कृत विश्वविद्यालयस्य त्रिपुरा परिसरस्य व्याकरण विभागस्य अध्यक्षाः भवन्ति। अत्र तैः आगतं पुनः बहुकालं यावत् पाठितं, होराद्वयं प्रातः पुनः मध्याह्ने पुनः रात्रौ एवं महान् कालः अध्यापने तैः यापितः अस्ति। तस्मात् तेभ्यः पुनः पुनः अहं धन्यवादान् विज्ञापयामि। एवमेव ते पुनः अपि आगच्छन्तु इति निवेदयामि। अत्र समुपस्थितेभ्यः सर्वेभ्यः अपि शोधच्छात्रेभ्यः धन्यवादान् विज्ञापयामि। अन्येभ्यः छात्रेभ्यः अपि धन्यवादान् विज्ञापयामि। पुनः ये सहयोगिनः सन्ति मिलनादयः, तैः अपि नियमेन परिश्रमेण च कार्यं सम्पादितम् अस्ति। तस्मात् तेभ्यः अपि अहं धन्यवादान् विज्ञापयामि। एवं सर्वेभ्यः धन्यवादान् विज्ञाप्य अहम् अत्रैव विरमामि। नमः सर्वेभ्यः धन्यवादाः। आप्यायन्तु ममाङ्गानि प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्वनिराकरणं मे अस्तु तदात्मनि निगते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपाङ्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।